सीदसादनं श्रीमन्महागणाधिपतये नमः। ॐ सुमुखच्चैकदन्तच्चैव लम्बोदरच्चविघ्नाशोगणाधिपः धूम्रकेतगणादिक्षोपालचन्द्रगजाननः द्वादशैतान्नामानि पडय च यादवे विद्यारम्भे विवाहे च प्रवेशनिर्गमे तदा सङ्ग्रामसङ्कटच्च विघ्नस्तस्य जातिं शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्ते। हे हे रम्भत्वम्बिका ध्वजः सिद्धिबुद्धिप्रदायिकाय श्रीमन्महागणाधिपतये नमः। प्रारम्भकाले निर्विघ्नमस्तु दीपप्रज्वाले विनियोगः। ॐ गणानां प्रारम्भकाले निर्विघ्नमस्तु महागणपति स्मरणपूर्वकं श्रीमन्महालक्ष्मः सरस्वती महाकाली त्रिगुणात्मकं शक्तिश्रीमाता वाग्देश्वरी देवताभ्यो नमः। शिवाभ्यासोऽन्याद्य ब्रह्मणदेवराल्पे वैवस्त्रते कैकप्रथमपाध्ये बुद्धिपे दक्षिणे तीरे शालिवाहनशके हस्तमत्तुरनवत्येव विश्वावसुनाम संवत्सरस्य शुभत्वशुभनक्षत्रशुभकरणे एवं गुणविशेषविशिष्टाय मम उपाध्युक्ते क्षेत्रकारक श्रीपरमेश्वरप्रत्यर्थं अथ श्रीमन्महाभक्तञ्च नमः पूजिताभ्युर्वादश्रीणां हुरियम्मदेवी सर्वभक्तसद्ध कुटुम्बस्य परिवारस्य लक्ष्मस्ते विजयविजयायुर्गेश्वरी सकलिष्टासिद्धिप्राप्त्यर्थं धनकनकादिवस्तुवाहनादिष्टेश्वरी उत्तरोत्तरवृद्धिप्राप्त्यर्थं प्रातःकाले न विशेषपूजनं च करिष्ये। ॐ गणानां गणपतिं हवामहे कविं मुपवस्तु ज्येष्ठाचार्य ब्रह्मणं ब्रह्मणस्पदानः श्रीमन्महागणाधिपतये नमः। ॐ भद्रं कर्णे विश्रुणयाम देवां भद्रं पशुभिरेत्रः शरीरे सुष्ठुवागुं स्वस्ति देशमदेवयतायेन इन्द्ररुद्रश्वः स्वस्ति नो भूषा विश्ववेदाः स्वस्ति नो नक्तार अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्ददातु। स्वस्ति महालक्ष्मः सरस्वती महाकाली त्रिगुणात्मिका शक्ति श्रीमाता वाग्देश्वरी देवताभ्यः अथ अष्टोत्तरमहापूजाम्। ॐ ह्रींकार्यै नमः, ॐ वाण्यै नमः, ॐ कल्याण्यै नमः, ॐ रुद्राण्यै नमः, ॐ रमाय नमः, ॐ कारुण्यै नमः, ॐ ज्ञान्यै नमः, ॐ ज्ञानवृत्त्यै नमः, ॐ ऐङ्काम्यै नमः, ॐ महामायै नमः, ॐ मातङ्ग्यै नमः, ॐ क्लीं क्लीं नमः, ॐ वरवर्णाय नमः, ॐ कारसदाय नमः, ॐ शर्वाणि नमः, ॐ शारदाय नमः, ॐ सत्याय नमः, ॐ सत्याय नमः, ॐ विमलाय नमः, ॐ विश्वाय नमः, ॐ ह्रींकार्यै नमः, वाण्यै नमः, कल्याण्यै नमः, रुद्राण्यै नमः, रमाय नमः, ॐ कारुण्यै नमः, ज्ञान्यै नमः, ज्ञानवृत्त्यै नमः, ऐं कलां नमः, महामाय नमः, मातङ्ग्यै नमः, क्लीं क्लीं नमः, वरवर्णाय नमः, ॐ कारसदाय नमः, शर्वाण्यै नमः, शारदाय नमः, सत्याय नमः, क्रौञ्चोच्चाय नमः, मुख्यमन्त्रादेवतानां देव्यै नमः, सर्वकलाकाराय नमः, विद्वाङ्गाय नमः, मातृकाय नमः, मान्याय नमः, शङ्कराय नमः, ईशान्य नमः, गिरिजाय नमः, गिर्वाणपूजिताय नमः, गौरी नमः, गुहचरण्य नमः, परनाथबिन्दुन्द्राय नमः, मणमुञ्जंसाय नमः, वरदाय नमः, वैभवाय नमः, नित्यमुक्ताय नमः, निर्मलाय नमः, निरावरणाय नमः, शिवाय नमः, कान्ताय नमः, शान्ताय नमः, धरणे नमः, धर्मानुत्ते नमः, सावित्र्यै नमः, गायत्र्यै नमः, विरजाय नमः, विश्वात्मने नमः, पुत्राय नमः, शरणैताय नमः, सर्वङ्गाय नमः, सच्चिदानन्दाय नमः, परेशदाकरणे नमः, चण्डे नमः, चण्डेश्वरी नमः, छत्राय नमः, काळाय नमः, कुमारी नमः, कुण्डले बालभैरवी नमः, चामुण्डाय नमः, मूलाधाराय नमः, मन्वन्त्याय नमः, मुनिपूजाय नमः, पिण्डाय नमः, चण्डिकाय नमः, मण्डलत्रय नमः, दुर्गाय नमः, पिण्डलाय नमः, महेश्वरी नमः, मनोन्मन्ये नमः, जगन्मातृकाय नमः, कण्ड शिशुमण्डनाय नमः, मृडान्यै नमः, पार्वतीं प्रवचने नमः, विमलाय नमः, विख्यात मधुमते मुख्यमहानि नमः, समते सुललिताय महिमते नमः, भावाय नमः, भोगार्थमय कमलाय काताय नमः, कराय नमः, त्रिपुरुषाय नमः, दमाय नमः, दयारस्मृताय नमः, अमृताय नमः, अंबिकाय नमः, अन्नपूर्णाय नमः, शिवाय नमः, शिवाय नमः, शुद्धाय नमः, सिंहवाहनाय नमः, शुभकराय नमः, सुप्रमदाय नमः, पावनपदाय नमः, पाशदाय नमः, परब्रह्मणे नमः, उमाय नमः, सहजाय नमः, सुनिके नमः, श्रीमन्महालक्ष्मी नमः, सरस्वती महाकाय नमः, त्रिगुणात्मिकां शक्ति श्रीमाता व्याघ्रेश्वर्यै नमो नमः। अष्टोत्तरपूजानन्तरं तद् धूपं समर्पयामि। आगमातन्तु देवानां। दर्शयामि। ॐ कल्याणं शुभं करोति आरोग्यं धनसम्पदं शत्रुविघ्ननाशाय दीपोज्ज्योतिरस्तुभ्यो नमः। हरि ॐ। हरिराजाधिराजाय प्रसय्य साहिनी नमो यं महेश्वराय गुरुभै समय काम कामाह्यं कामेश्वरैः मङ्गलमहानीलाञ्जनधूपदीपं समर्पयामि सकलभूषाक्षतां समर्पयामि। ॐ जातवेदसे सुनमाव सोममराय दीयतो हृदः दिवेदः सनं वर्षतति दुर्गानि विश्वावनामेव सिंहं दुरिदात्यग्निं वामग्निवर्णां तपसा ज्वलन्ति वैरोचनीं कर्मफलेषु जुष्टां दुर्गा देवीकं शरणमहं प्रपद्ये सुतरसे तरसे नमः। ॐ महालक्ष्मी महासरस्वती महाकाली दुर्गात्मिका श्रीमाता नागेश्वर्यै नमो नमः। श्रीजङ्गलं जय नमः। पार्वतीपते हर हर महादेव।